स्वस्ति श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री गुरुदेव्यै मातंग्यै नमः। श्री गुरुभ्यो नमः। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। भवति यदनुभावेन कोऽपि वाग्मी जडमतिरभिधन्तु जायते प्राज्ञमौलिः सकलवचनचेतो देवता भारती सा मम वचसि विदत्ता सन्निधिं मानसे च। ध्यायेयं रत्नपीठे शुककलमणिते शृण्वतीं श्यामलाङ्गीं न्यस्तेकाङ्घ्रीं सरोजे शशिशुकलधरां वल्लकीं वादयन्तीं कल्हारबद्धमालां नियमितविलसत् चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिभावाम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। मूर्खं करोति विद्वांसं नास्तिकं चास्तिकं मुदा यत्कार्यं तमहं वन्दे श्रीकृष्णशङ्करशास्त्रिम्। सर्वेभ्यः शारदीय नवरात्र पर्वणः हार्दिक्यः शुभकामनाः। परमश्रद्धेयाः परमपूज्याः श्री भागवत विद्यापीठे राराजमानाः भगवन्तः रसराजप्रभवः श्री रसराज चरण कमल कुंतलदस्सु नित्यं भगवल्लीला श्रवण मनन निधिध्यासनपराः अस्माकं सद्गुरवः श्री कृष्णचंद्र शास्त्रिणः श्री दादाधिचरणाः येषां कृपातो वयमद्य भामः तद्दादृशाः अस्मदीयाः श्री वरदत्तो संस्कृत महाविद्यालयस्य सर्वेपि नाना शास्त्रावार पारदृश्वानः गुरवः छात्राणां शास्त्र जिज्ञासा शमनकुशलाः शास्त्र शंका पंकांक प्रक्षालन पटीयांसः गुरवः पुनश्च विज्ञान माध्यमेन कार्यक्रमम् अमुं पश्यन्तः नाना प्रान्तेभ्यः समुपस्थिताः
श्रोतारः सज्जनाः सज्जनाश्च। अद्य पुनः महदानन्दस्य विषयः यत् संस्कृतभारती सौराष्ट्रप्रान्तः कच्छप्रदेशः तन्माध्यमेन अद्य नवरात्रपर्वणि त्रिशक्त्युपासना इति कार्यक्रमोऽयं समायोजितः। पुनश्च तत्संयोजकेभ्यः मान्योर्येभ्यः आदरणीयेभ्यः डॉक्टर श्री अत्रि कुमार राजगुरु महोदयेभ्यः दत्तावसरेभ्यः हार्दानि अभिनन्दनानि वितीर्य पुनश्च येन्ये संयोजकाः तेभ्यश्च हार्दानि अभिनन्दनानि वितीर्य नवरात्रपर्वणि त्रिशक्त्युपासना इत्यत्र दुर्गा सप्तशत्यां मध्यमचरित्रस्य यथा गीतं यथावति किञ्चित् भगवत्याः सुरदेव्याः रासराजेश्वर्याः वाक्पुष्पैः अभ्यर्चनं पूजनं कर्तुं प्रयतिष्ये। परमकृपालु परमात्मनः अनन्तया असीमया च कृपया पुनश्च भगवत्याः राजराजेश्वर्याः त्रिगुणात्मिकायाः जगदम्बिकायाः उपासनायै उत्तमानि दिवसानि तदेव शारदीय नवरात्रिपर्व। अत्र च वयं समाहिताः अस्मिन् कार्यक्रमे सर्वेषां स्वागतं व्याहरामि। पुनश्च कोविड-19 कोरोना महामारी मध्ये अस्माकं पार्श्वे समययापनाय बहवः संसाधनानाम् उपलब्धिः बहूनां वर्तते। तत्र च अस्माभिः साधनद्वयम् उपलभ्यते। एकमस्ति मनोरञ्जनाय पुनश्च एकमस्ति मनोमन्थनाय। मनोरञ्जन मनोमन्थनयोः मध्ये ये विद्यायाः समुपासकाः ये च भगवत्याः सुरसरस्वत्याः समाराधनैकनिष्ठाधिष्ठिताः भवन्ति ते सर्वेपि समयस्य सदुपयोगं कुर्वन्तः भवन्ति। तत्र भगवत्कृपा यदि भवति चेदेव मनोरञ्जनं विहाय मनोमन्थनमार्गे वयम् अग्रगामिनः भवितुम् अर्हाः भवेम। अत्र खलु भगवत्कृपा नाम किं? तत्र अस्माकं गुरवः येषां वचांसि भवद्भिः प्रपरह्यः श्रुतानि डॉक्टर श्री योगेश भाई पंड्या महाभागाः ये च अत्र कर्णावत्याम् अहमदाबाद मध्ये श्री वर्धन संस्कृत महाविद्यालये प्राध्यापकाः सन्ति। स एव अस्माकं गुरवः। तैः कृपा विषये बहु सम्यक् चिन्तितं। तैश्च उपदिष्टं यत् कृपा नाम किं? कुर्वन्तं पाति इति कृपा। जीवने यः किमपि करोति यस्य कश्चन प्रयासः वर्तते तं प्रयासम् उपलक्ष्य तद्वीक्ष्य भगवान् सच्चिदानन्दः भगवती राजराजेश्वरी तस्योपरि कृपां कुरुते। कृपा अपि एवमेव न लभते। तदर्थमपि अस्माभिः प्रयतितव्यं भवति। उद्यमः
साहसः धैर्यं बुद्धिः शक्तिः पराक्रमः षडेते यत्र वर्तन्ते तत्र दैवं सहायकम्। एते षड्गुणाः अवश्यं यदि स्युः चेदेव भगवतः कृपा भवितुम् अर्हति। विश्वस्मिन् वयं नानाक्षेत्रेषु पश्यामः चेत् बहवः पटीयांसः जनाः भवन्ति स्वस्वक्षेत्रे, किन्तु तएव अग्रगामिनः सफलाः वा भवन्ति येषाम् उपरि भगवतः कृपा वर्तते। अतः भगवतः परमकृपया वयमत्र समाहिताः। तत्र च कठोपनिषदि उक्तं यत् श्रेयश्च प्रेयश्च मनुष्यमेतः तौ संपरीत्य विविनक्ति धीरः श्रेयो हि धीरो विप्रेयसो गृणीते प्रेयो मन्दो योगक्षेमात् गृणीते। नाम अस्माकं पुरस्तात् वस्तुद्वयं वर्तते, श्रेयः प्रेयः च। यः मनोरञ्जनविषये धारणां धृत्वा अग्रगामी भवति सः प्रेयो मार्गे गच्छति, किन्तु यः मनोमन्थनविषये अधिकं चिन्तयति, समयस्य सम्यक् उपयोगं कुरुते, सः मनोमन्थनमार्गगामी भवति। अतः अस्माभिः अद्य अस्यां व्याख्यानमालायाम् अर्थात् द्वितीये सत्रेऽस्मिन् मध्यमचरित्रस्य दुर्गासप्तशत्याः मध्यमचरित्रस्य अस्माकं क्लिश्यते। एवञ्च भगवत्याः राजराजेश्वर्याः महालक्ष्म्याः कृपाकटाक्षप्राप्त्यर्थं वयं प्रयत्नं कुर्मः। प्रथमचरित्रे अस्माभिः प्रपरह्यः दृष्टं यत् सुरथो नाम राजा समस्ते क्षितिमण्डले सुरथो नाम यः राजा आसीत् सः पुनश्च तेन सह अपरः समाधिर्नाम वैश्यः आसीत्। ताौ उभावपि कुत्र सम्प्राप्तौ? वने कानने। तौ जीवस्वरूपौ स्तः। वयमपि जीवाः तादृशः संसारटाभ्यां संसारस्वरूपी अटव्यां वयं संलग्नाः संवित्ताः। अस्यां च अटव्याम् अस्माभिः कस्य अन्वेषणं क्रियते चेत् परमचिदानन्दघनश्यामस्वरूपस्य भगवतः चिदात्मकस्वरूपस्य अन्वेषणं क्रियते। स्वात्मनश्चापि अन्वेषणं क्रियते चेत् संसाराटव्यामस्याम् अस्माभिः भगवतः अन्वेषणं क्रियते। तदानीम् एका पंक्तिः मनसि समायाति। जंगल जंगल ढूंढ रहा है मृग अपनी कस्तूरी को। जंगल जंगल ढूंढ रहा है मृग अपनी कस्तूरी को। कितना मुश्किल है तय करना, कितना मुश्किल है तय करना खुद से खुद की दूरी को। स्वात्मनः आत्मनीति अध्यात्म इति अध्यात्म शब्दस्य व्याख्या अस्माभिः ज्ञाता। तत्र इंटरनल यात्रा भवति। आध्यात्मिक यात्रा अर्थात् स्वस्मिन्नेव अस्माभिः यात्रा कर्तव्या भवति चेत् स्वयं कुत्र स्मः एवं कुत्र गन्तव्यम् इत्यनेन उभयोः द्वयोः ध्यानं स्यात्। भगवान शंकराचार्य कथयति कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः। अर्थात एतत् सर्वमपि अस्माभिः अस्यां संसाराटव्याम् अन्वेषणीयं भवति। यदा मृगः स्वनाभ्यां स्थिता कस्तूरी भवति तस्याः सौगन्ध्यं समवाप्य कुतः तद् लभते
इति अन्वेषणार्थम् इतस्ततः परिभ्रमणं करोति मृगः मृग्यते इति मृगः अन्विष्यमाणं भवति किन्तु तत्र अन्वेषणं करोति किन्तु स्वात्मनि न पश्यति अतः स्वात्मनि अस्माभिः अवलोकनं कर्तव्यं तदर्थं वयम् अत्र समुपस्थिताः सुरथो नाम राजा एवञ्च समाधर नाम वैश्यः अरण्ये सम्प्राप्तः तदानीं तयोः उपरि भगवत्कृपा अभवत् एवं तु एकः यः पृथ्वीपतिः राजा वर्तते सः स्वं राज्यं त्यक्त्वा अत्र सम्प्राप्तः पुनश्च अपरः वणिक् वर्तते यश्च स्वबन्धुभिः गृहात् निरासितः निराकृतः तादृशः किन्तु तथापि उभावपि राजा राज्यस्य विषये पुनश्च वैश्यः स्वीय परिवारस्य विषये चिन्तनं मननं सातत्येन करोति तस्मिन्नेव अन्तराले ताभ्याम् एकः आश्रमः दृष्टः स च आश्रमः मुनेः समाधेः आसीत् स च मुनेः मेधा ऋषेः आसीत् मेधा ऋषेः आश्रमे तो यदा सम्प्राप्तौ यत् आश्रमम् अवाप्य तत्र ऋषिवर्यं प्रार्थितवन्तौ एवञ्च स्वीय मनसः या व्यथा वर्तते सा तेषां पुरः स्थापिता यत् स्वजनैः गल्लुब्धैः अहं गृहात् निराकृतः पुनश्च राजा वदति यत् अहं स्वीयं राज्यं त्यक्त्वा अत्र आगतः किन्तु तथापि राज्यस्य चिन्ता महती भवति पुनश्च परिवारस्य चिन्ता महती भवति किमर्थमेतत् सर्वं भवति खलु इति यदा पृष्टं तदा मेधा ऋषिः उवाच किमुवाच यत् ज्ञानिनाम् अपि चेतांसि देवी भगवती हि सा बलादात् कृष्यमोहाय महामायां प्रयच्छति अत्र अपि इति शब्दे ध्वनिः वर्तते ज्ञानिनाम् अपि चेतांसि अर्थात् ये अज्ञानिनः भवन्ति सांसारिकजीवाः भवन्ति तेषां कृते तु माया भवति एव निश्चितरूपेण किन्तु ये ज्ञानिनः भवन्ति ये मुनयः भवन्ति ये पुनश्च परब्रह्मोपासनपराः भवन्ति तादृशाः ये भवन्ति तेषां कृतेपि तेषामपि चेतांसि इयं भगवती देवी महामाया प्रभावेण आकर्षयति चेतांसि अतः ज्ञानिनां चेतांसि देवी भगवती सा बलादाकृष्य मोहाय किं प्रयच्छति महामायां प्रयच्छति अतः इयं माया देवी ह्येषा गुरुमयी मम माया दुरत्या भगवद्गीतायां भगवान् स्वयं कथयति यत् गुरुमयी माया वर्तते या च दुरत्या वर्तते तादृशी इयं माया चेत् तदनन्तरं राज्ञे मध्यमचरित्रे द्वितीये तत्र प्रवेशं कारयन् ऋषिः कथयति यत् मध्यमचरित्रस्य ऋषिः महालक्ष्मीर्देवता पुष्णिच्छन्दः शाकम्भरीशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थं मध्यमचरित्र जपे विनियोगः अस्य मध्यमचरित्रस्य विष्णुः स्वयं ऋषिः वर्तते देवता का इति उच्यते चेत् महालक्ष्मी देवता वर्तते पुष्णिच्छन्दः वर्तते शाकम्भरी शक्तिः वर्तते दुर्गा बीजं वायुस्तत्त्वम् एवं यजुर्वेदः स्वरूपं वर्तते अत्र महालक्ष्म्याः माहात्म्यं वर्तते यतोहि महालक्ष्मी प्रीत्यर्थं जपे विनियोगः अर्थात् मध्यमचरित्रस्य त्रयोऽध्यायाः द्वितीयोऽध्यायः तृतीयोऽध्यायः चतुर्थोऽध्यायः एते त्रयोऽध्यायाः मध्यमचरित्रेण चरित्रत्वेन परिगण्यन्ते एषु त्रिषु अध्यायेषु महालक्ष्म्याः माहात्म्यं वर्तते यतोहि महालक्ष्मी प्रीत्यर्थम् इति पुनश्च लक्ष्मी नाम किं का व्याख्या
इति जिज्ञासायां भूतायां सत्यां लक्षयति पश्यति उद्योगिनम् इति लक्षिधातुः लक्ष्यर्मुट् इति गुणादिसूत्रेण ई प्रत्यये मुट् आगमे च लक्ष्मी शब्दः निष्पद्यते। अर्थात् लक्ष्मी नाम किं? लक्षयति पश्यति उद्योगिनम्, यः जनः यः मानवः स्वजीवने उद्योगं कुरुते, परिश्रम कुरुते, नैरन्तर्येण कुरुते, तादृशो यः जनः भवति तं जनं का पश्यति? लक्ष्मी पश्यति। पुनश्च पश्यति यद् अयम् उद्योगी वर्तते, तदनन्तरं तत् सकाशं गच्छति। उद्योगिनं पुरुषसिंहं पयति लक्ष्मीः देवेन देयमिति का पुरुषा वदन्ति इति सुभाषितेषु अस्माभिः श्रूयते। अर्थात् यः उद्योगी भवति तम् एव पुरुषसिंहं लक्ष्मी पयति स्वयम्। अतः अस्माभिः तत् अवधेयं यदि लक्ष्म्याः प्राप्तिः कर्तव्या चेत् उद्योगः अवश्यं कर्तव्यः। अतः अत्र मध्यमचरित्रे महालक्ष्म्याः माहात्म्यं वर्तते, तच्च ध्यानम्। ओम अक्षस्रक्परशुं गदेषु ईशं पद्मं धनुष्कुण्डिका दण्डं शक्तिमसिन्दजं घण्टां सुराभाजनं शूलं पाशसुदर्शने ददति हस्ते प्रसन्नानना सेवे शैलविवृद्धिनी महालक्ष्मीं सरोजस्थिता। सेदिभ नाम महिषासुरः, तस्य मर्दिनी इति सेदिभमर्दिनी चेत् द्वितीयाध्याये मेधा ऋषिः सुरथराजा एवं च समाधिवेश्यः इत्युभयोः कृते देवी माहात्म्यान्तर्गतं महिषासुरद्वारा देवानां यः पराजयः समभवत्, पुनश्च तदनन्तरं पराजिताः सर्वेपि देवाः भगवन्तं ब्रह्माणं पुरस्कृत्य यत्र ईशगरुडध्वजौ भगवान् शिवः एवं विष्णुः यत्र स्थितौ आस्तां तत्र ते सर्वेपि गतवन्तः। पुनश्च तत्र गत्वा देवैः स्वव्यथा निवेदिता, स्वर्गात् निराकृताः सर्वे तेन देवगणाः भुवि विचरन्ति यथा मृत्या महिषेण ददाति। अर्थात् महिषासुरेण देवान् पराजित्य इन्द्रः स्वर्गात् निराकृतः, सर्वेपि देवाः स्वर्गात् निराकृताः। पुनश्च यथा कश्चन सामान्यः मानवः पृथिव्याम् अटति तथैव सर्वेपि देवाः अटन्तः आसन्, भ्रमन्तः आसन् पृथिव्याम्। पुनश्च ते दुःखीभूताः सर्वेपि देवाः तत्र पुनः भगवन्तं ईशं विष्णुं च शरणं ययुः। तत्र गत्वा भगवन्तं प्रार्थितवन्तः। पुनश्च देवतानां तेजसा देव्याः प्रादुर्भावः तस्य कथा अत्र द्वितीयाध्याये, पुनश्च महिषासुरसेनायाः वधस्य अस्मिन् द्वितीयाध्याये उल्लेखः वर्तते। तत्र द्वितीयाध्याये एक उवाच, पुनश्च 86 श्लोकाः सन्ति। पुनश्च तत्र आहत्य 69 श्लोकाः सन्ति। इत्थं रूपेण तत्र भगवत्याः चरितमाध्यमेन महिषासुरसेनायाः विध्वंसः भगवत्याः कथं कृतः इत्यस्मिन् सन्दर्भे द्वितीयोऽध्यायः वर्तते। तृतीये च अध्याये महिषासुरस्य 8 सेनापतयः आसन्, तेषां वधः भगवत्या कथं कृतः इत्यस्मिन् सन्दर्भे तत्र सर्वं प्रतिपादितं वर्तते। पुनश्च महिषासुरस्य वधः कथं कृतः इत्यस्मिन् सन्दर्भेपि तृतीयाध्याये निरूपणं प्राप्यते। अत्र तृतीयाध्याये उवाचत्रयं, पुनश्च 41 श्लोकाः आहत्य 44 श्लोकाः सन्ति। पुनः अपरे चतुर्थेऽध्याये तत्र इन्द्रादिभिः देवैः स्तुतिः
स्तुतिः कृता वर्तते भगवत्याः शक्रदाय स्तुतिः इति नाम्ना प्रसिद्धा इयं स्तुतिः चेत् तत्र चतुर्थेऽध्याये उवाच वै च पुनश्च अर्धश्लोकद्वयं पुनश्च त्रयोविंशतिसङ्ख्यकाः वसन्ततिलकछन्दसि श्लोकाः सन्ति पुनश्च अनुष्टुप्छन्दसि 12 श्लोकाः आहत्य 42 श्लोकाः अत्र चतुर्थेऽध्याये निरूपिताः तत्र कथानकं किम् आगच्छति सर्वम् अस्माभिः ज्ञायतेव श्रूयतेव भूयः इति सुप्रसिद्धं द्वितीये तृतीये चतुर्थेऽध्याये च ताः कथाः सन्ति किन्तु अत्र मृगसप्तशत्याः विषये अस्माकं मनसि कतिपय प्रश्नाः साहज्येन समुपस्थिताः भवन्ति तेषां विषये किञ्चित् विशेषरूपेण वक्तुमीहे अत्र मम मित्रं श्री सोमनाथ विश्वविद्यालयस्य पुराणसङ्कायस्य अध्यक्षः डॉक्टर पंकजभाई रावल मुहुर्मुहुः वदति यत् कर्मकाण्डे दर्भस्य एव च शास्त्रचर्चायां सन्दर्भस्य अत्यन्तम् आवश्यकी भूमिका भवति अतः अत्र सन्दर्भिणामि भुवनेश्वरी संहिता भुवनेश्वरी संहितायां मृगसप्तशत्याः विषये उक्तं यत् यथा वेदाः प्रामाणिकाः सन्ति एवं अनादि वेदाः सन्ति यस्य कर्ता न कश्चन तादृशाः एव वेदाः तथैव अत्र दुर्गासप्तशती अपि अनादिकालात् प्रचलिता तथा यदा श्रीमद्भागवतं भगवतः श्रीकृष्णस्य वाङ्मयस्वरूपं तथैव दुर्गासप्तशती भगवत्याः राजेश्वर्याः दुर्गादेव्याः वाङ्मयस्वरूपं वर्तते चेत् दुर्गासप्तशती विषये कतिपय प्रश्नाः मनसि समुपस्थिताः भवन्ति यदा मार्कण्डेयपुराणे दुर्गासप्तशती वर्तते किन्तु दुर्गासप्तशत्यां वयम् अध्यायस्य प्रारम्भे ध्यानस्य ये श्लोकाः सन्ति ते कुतः समागताः इति कश्चन महान् प्रश्नः कारणं तस्य उल्लेखः मार्कण्डेयपुराणे नास्ति एव कुतः तेषां प्राप्ताः इति चेत् ते सर्वेपि ध्यानस्य श्लोकाः शाक्त आगमतः स्वीकृताः सन्ति पुनश्च त्रयाणां चरितानां तात्पर्यं किमर्थं दुर्गासप्तशत्यां विभाजनत्रयं कृतं किमर्थं चरित्रत्रयम् इति चेत् तत्र जिज्ञासायां समुत्पत्त्यां सत्यां प्रथमचरित्रं क्रियाशक्तिः वर्तते या च महाकालीस्वरूपस्य द्योतकं वर्तते द्वितीयचरित्रं द्रव्यशक्तिः वर्तते यच्च महालक्ष्म्याः स्वरूपस्य द्योतकं भवति पुनश्च उत्तरचरित्रं ज्ञानशक्तिः वर्तते यच्च महासरस्वती देव्याः स्वरूपं वर्तते इत्थं रूपेण त्रयाणां चरितानां निरूपणं तत्र दुर्गासप्तशत्यां वर्तते पुनश्च ऐं ह्रीं क्लीं इति बीजत्रयाणां तात्पर्यं किं यदा वयं प्रथमचरित्रस्य प्रारम्भं कुर्मः तत्र ऐं इति बीजमन्त्रेण प्रारम्भः भवति पुनश्च मध्यमचरित्रस्य प्रारम्भे ह्रीं इति बीजेन प्रारम्भः भवति पुनश्च उत्तरचरित्रस्य क्लीं इति बीजेन प्रारम्भः भवति चेत् एतत् कथं भवति इति जिज्ञासायां तत्र रुद्रयामलस्य गौरीतन्त्रे उल्लेखः वर्तते यत् ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणी बीजरूपी नमोस्तुते अर्थात् ऐंकारः यः वर्तते सः सृष्टिस्वरूपः वर्तते ह्रींकारः प्रतिपालनस्वरूपः वर्तते क्लींकारश्च कामस्वरूपः वर्तते एतेषां त्रयाणामपि अस्माकं जीवने अत्यन्तम् आवश्यकता वर्तते अतः तदर्थम् अत्र ऐं ह्रीं क्लीं त्रयाणां बीजानां तत्र उल्लेखः मृगसप्तशत्यां प्रत्येकं चरित्रस्य प्रारम्भे भवति पुनश्च प्रत्येकं चरित्रे कति
देव्या देवीनाम् उल्लेखः वर्तते इति चिन्त्यते चेत् प्रत्येकस्मिन् चरित्रे सप्त सप्त देवीनाम् उल्लेखः वर्तते। प्रथम चरित्रे सप्त, मध्यम चरित्रे सप्त, उत्तर चरित्रे सप्त। काष्ठाः देव्यः इति जिज्ञासायां प्रथम चरित्रे काली अतएव महाकाली स्वरूपः प्रथम चरित्रं काली तारा छिन्नमस्ता सिंही भुवनेश्वरी बाला एवं पूजा। मध्यम चरित्रे प्रप्रथमम् आगच्छति महालक्ष्मी, अतः महालक्ष्मी स्वरूपात्मकं मध्यम चरित्रं। तत्र लक्ष्मी ललिता काली दुर्गा गायत्री सावित्री ब्रह्माणि एताः सप्तदेव्यः। पुनश्च उत्तरचरित्रे सरस्वतीतः प्रारम्भो भवति, अतः उत्तरचरित्रं तस्य देवी वर्तते सरस्वती चेत् सरस्वती माहेश्वरी कौमारी वैष्णवी वाराही नारसिंही चामुण्डा एताः सप्तदेव्यः तत्र सन्ति। अतः पुनश्च दुर्गासप्तशत्यां एवं दृश्यते चेत् मार्कण्डेयपुराणे तु केवलं 13 अध्यायाः एव सन्ति चेत् कवचं अर्गला कीलकं पुनश्च अन्ते रहस्यत्रयम् एतत् सर्वं कुतः सम्प्राप्तम् इति जिज्ञासा भवति चेत् योगरत्नावल्याम् उक्तं यत् यथा सर्वमन्त्रेषु बीजशक्तिकीलकानां प्रथमम् उच्चारणं भवति तथैव अत्र सप्तशतीपाठेऽपि अर्थात् कवचं वीरमादिष्टम् अर्गला शक्तिरुच्यते कीलकं प्राहुः सप्तशत्यां महामनोः। अर्थात् कवचं बीजम् उद्दिष्टं वर्तते, पुनश्च अर्गला शक्तिः उच्यते, पुनश्च कीलकं वर्तते। अतः अस्माभिः सप्तशत्याः यदि तन्माध्यमेन देव्याः आराधनं क्रियते, अनुष्ठानं क्रियते चेत् अवश्यम् अस्माभिः पूर्वं कवचं अर्गला कीलकं पुनश्च अन्ते रहस्यत्रयं कर्तव्यं भवति। अतः दुर्गासप्तशत्याः षडङ्गस्वरूपेण कवचं अर्गला कीलकम् इति आरम्भे अन्ते च प्राधानिकं वैकृतिकं मूर्तिरहस्यं भवति। पुनश्च दुर्गासप्तशत्याः कति टीकाः उपलभ्यन्ते इति चेत् 31 टीकाः दुर्गासप्तशत्याः उपरि सन्ति, किन्तु तासु टीकासु सप्तसु सम्प्रति सप्तटीकाः एव उपलभ्यन्ते। तत्र सप्तशती सप्तटीका इति नाम्नः कश्चन ग्रन्थः मुम्बैतः प्रकाशितः वर्तते चेत् तन्माध्यमेन अस्माभिः ज्ञातुं शक्यते यत् दुर्गाटीका गुप्तवती चतुर्धरी शान्तदेवी नागोजी भट्टी जगच्चन्द्रचन्द्रिका एवं कौशोद्धार इति सप्तटीकाः दुर्गासप्तशत्याः अत्यन्तं प्रसिद्धाः सन्ति चेत् एतासां सर्वासामपि माध्यमेन वयं विशेषं चिन्तनं कर्तुं प्रभवेम। अधुना मध्यमचरित्रे द्वितीयाध्याये महिषासुरसैन्यस्य वधः कथम् अभवत् इत्यस्मिन् विषये वयं चिन्तयामश्चेत् द्वितीयाध्याये मेधाऋषिः सुरथनाम्ने राज्ञे पुनश्च समाधिनाम्ने वेश्याय सर्वं महिषासुरसैन्यस्य वधः कथम् अभवत् इत्यस्मिन् सन्दर्भे बभाणे। तत्र ऋषिरुवाच ओम ह्रीं ऋषिरुवाच देवासुरभूतियुद्धं पूर्णप्रस्तुतं पुरा महिषेसुराणाम् अधिपे देवानां च पुरन्दरे शतम् अप्तशतं पुरा देवासुरं युद्धम् अभूत्। तत्र महिषासुरः यः आसीत् स आवान् बलवान् आसीत् यत् तेन देवाः अपि पराजिताः बभूवुः। ये च देवाः पराजिताः हताधिकाराः ते सर्वेपि स्वर्गात् निराकृताः। अतः ते देवाः यत्रेष गरुडध्वजो ईश एवं गरुडध्वज अर्थात् भगवान् विष्णुः यत्र उभौ आस्तां तत्र गतवन्तः तत्र गत्वा सर्वं निवेदनं ब्रह्मणः मुखे न तत्र कारितं चेत् तेषां समस्यां श्रुत्वा तावपि उभौ देवो कुपितौ सञ्जातौ चेत् तयोः प्रभावेण भृकुटीकुटिलात्तस्य अर्थात् गुरुभृङ्गमात्रेण तत्र एकम् अत्यन्तं जाज्वल्यमानं तेजं समुद्भवत्
तेजसी सर्वेपि देवाः स्वं स्वं तेजं समर्पितवन्तः। तेन एका स्त्री समुद्भवत्, सा च स्त्री दुर्गा देवी। सर्वेपि देवाः स्वीय तेजोंशेन तत्र किमपि स्वात्मानः ये उत्तमाः गुणाः आसन् तान् गुणान् स्थापितवन्तः। तेन च कारणेन सा स्त्री, सा दुर्गा देवी अत्यन्तं बलवती अभवत्। पुनश्च अतुलं तत्र तेजः सर्वदेव शरीरजम् एकस्तत्तद्वर्णारी व्याप्तलोकत्रयं पुरुषः। सा नारी, सा दुर्गा देवी तावती तेजोमयी अभवत् यत् तस्याः प्रकाशः त्रिषु लोकेषु व्याप्तः अभवत्। तेन च भयभीतः दानवः महिषासुरः तत्सर्वं दृष्ट्वा आश्चर्यम् अनुभवत्। स च उक्तवान् यत् किमेतदिति क्रोधात् आभाष्य महिषासुरः, एतत् किमस्ति, तेजः कुतः समागतम् एतत् इति विचिन्त्य सः युद्धाय सज्जः अभवत्। पुनश्च सः महिषासुरः अष्टसेनापतिभिः सह युद्धार्थं प्रयाणं करोति। ते च अष्टौ सेनापतयः के आसन् इति चेत् तत्र प्रमुखः सेनापतिः चक्षुर् आसीत्, तदनु चामरः, उदग्रः, महाहनुः, असिलोमा, भास्करः, परिवारितः एवं बिडालः, इमे अष्टौ सेनापतयः आसन्। तैः सह तत्र युद्धाय सः जग्मुः चेत् तत्र गत्वा एभिः सेनापतिः सह तेषां साहाय्येन महिषासुरः युद्धम् अकरोत्। पुनश्च युद्धे भयंकर समरांगणे तत्र सर्वेपि दैत्याः देव्याः हताः। ते च तावन्तः मर्दिताः इति वक्तुं शक्नुमः। कारणं न केवलं हताः, चूर्णीकृताः देव्याः चेत् भयंकरं युद्धम् अभवत्। अस्मिन् युद्धे बहवः निहताः, केचित् निपतिता भूमौ भिन्नाः शूलेन वक्षसि, एकबाहवक्षिचरणाः केचित् दिव्यादिजाताः, अर्थात् वक्षसि भिन्नाः, अर्थात् शिरोच्छेदेन ते कबन्धेन अपि युद्धम् अकुर्वन् असुराः। तावत् भयंकरं युद्धम् अत्र अभवत्। पुनश्च देव्या केचन दैत्याः एकबाहौ कृताः, केचित् एकाक्षयः कृताः, केचित् एकचरणाः कृताः, किन्तु तथापि ते दैत्याः एकेन चरणेन एकेन च हस्तेन युद्धाय सज्जाः अभवन्। एतादृशम् अतुलम् अद्वितीयं युद्धं तत्र अभवत्। तत्र पुनश्च सर्वेपि ये दैत्याः देव्या मर्दिताः, तेन च ते भयभीताः, तत्र सैन्यं यदासीत् महिषासुरस्य तत् नाशं कृपेति चेत् देवाः अत्यन्तं प्रसन्नाः अभवन्। पुनश्च ते देवाः आकाशतः तत्र देव्याः उपरि पुष्पवृष्टिम् अकुर्वन्। देव्या गणेशस्तत्र कृतकृतमासुरैः यथेषां कुसुमदेव पुष्पवृष्टिं कुर्वन्ति। पुनश्च तृतीयाध्याये सेनापतिसहितः महिषासुरः हतः भगवत्या, तस्य उल्लेखः वर्तते। तत्र प्रप्रथमं सैन्यस्य विनाशं दृष्ट्वा चक्षुर्नामः असुरः आसीत्, सः अम्बिकया सह साक्षात् युद्धाय आगच्छत्। निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनाचक्षुरकोपात् ययो युद्धं तथाम्बिका, अम्बिकया सह युद्धाय सः चक्षुर् एकाकी गतवान्, किन्तु भगवत्याः सोऽपि निपातितः। पुनश्च तस्य मरणानन्तरं गजारूढो भूत्वा चामरः युद्धाय गतवान् चेत् सोऽपि भगवत्याः क्षणेन निपातितः। तदनन्तरम् उदग्रः, पुनश्च बाष्कलः, पुनश्च उग्रास्यः, उग्रवीर्यः, दुर्मुखः, दुर्धरः, बिडालः, एते सर्वेपि ये सेनापतयः आसन् महिषासुरस्य, ते सर्वेपि देव्या लीलया हताः, क्षणमात्रेण हताः, क्रीडामात्रेण क्रीडाव्याजेन हताः ते सर्वेपि। पुनश्च इदानीं महिषासुरः चिन्तयति यत् इदानीं मया साक्षात् देव्या सह युद्धं कर्तव्यं भवति चेत् तयोः द्वयोः मध्ये तुमुलं युद्धम् अभवत् चेत् तस्मिन् युद्धे महिषासुरः माहिषेण स्वरूपेण देवगणान्
त्रासयति। देव्याः यः सिंहः आसीत् सः सिंहोऽपि महिषासुरेण निपातितः। सिंहः अत्यन्तं बलवान् आसीत्, किन्तु तथापि माहिषेण स्वरूपेण महिषासुरेण सः सिंहः निपातितः। पुनश्च देवी क्रुद्धा अभवत्, तयोः मध्ये पुनः भयङ्करं युद्धम् अभवत्। क्षणमात्रं देवी महिषासुरं प्रति उवाच, गर्ज गर्ज क्षणं मूढ मधु यावत् वह्म्यहं, मया त्वयि हतेत्रैव गर्जिष्यन्त्यासु देवताः। भवान् वृथालापं करोतु हे महिषासुर, एतत् मधुपानं कृत्वा अहं पुनः युद्धं करिष्यामि। पुनश्च मधुपानानन्तरं भगवत्या सह महिषासुरस्य तुमुलं युद्धम् अभवत्। एवञ्च सा देवी एवम् उक्त्वा समुत्पत्य सारूढातं महासुरः महिषासुरस्य उपरि आरूढा भूत्वा भगवती तया तेन सह युद्धम् अकरोत्। पुनश्च महिषासुरः तृतीयं स्वरूपं स्रष्टुं प्रयत्नं कृतवान्, किन्तु तस्मिन्नेव अवसरे भगवत्या त्रिशूलेन तस्य वधः कृतः। यस्य चित्रं वयम् आन्लैन् अपि बहुवारं द्रष्टुं शक्नुमः, अथवा तु भगवत्याः यत् महिषासुरमर्दिन्याः स्वरूपमस्ति तत्र त्रिशूलेन महिषासुरस्य वधं कुर्वती देवी चित्रे अपि वयं द्रष्टुं शक्नुमः चेत् अत्र तृतीये अध्याये अन्तिमचरणे महिषासुरस्य वधः अभवत्। तेन च कारणेन देवाः सन्तुष्टाः अभवन्। एवञ्च तुष्टोस्तां सुरां देवीं सह देव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ब्रह्मऋतुश्चाप्सरौ गणाः। देवाः अप्सरसः सर्वाः ते सर्वेपि इदानीं महिषासुरस्य वधेन तुष्टाः बभूवुः। पुनश्च देव्याः उपरि स्वर्गजपुष्पैः स्वर्गे तत्र यानि पुष्पाणि समुद्भवन्ति, तैः पुष्पैः देव्याः आराधनं कृतवन्तः। इत्थं रूपेण तृतीयोऽध्यायः सम्पन्नः भवति। पुनश्च चतुर्थेऽध्याये शक्रादिभिः देवैः देव्याः स्तुतिः कृता। सा च शक्रादयः इति नाम्ना प्रसिद्धा स्तुतिः वर्तते। गृहे गृहे प्रायः सर्वेपि स्तुतिम् इमां कुर्वन्ति चेत् शक्रादिस्तुतौ तत्र वसन्ततिलकाछन्दसः प्रयोगः कृतः। किमर्थमिति चेत् महिषासुरस्य वधानन्तरं देवानां जीवने वसन्तोत्सवः समागतः। अतः देवैः अनेन छन्दसा देव्याः स्तुतिः कृता चेत् वर्षिरुवाच शक्रादयस्वरूपिणा निहते दिव्यैर्ये इति इत्यतः प्रारभ्य स्तुतिः भवति चेत् महिषासुरस्य वधानन्तरं देवैः स्तुतिः कृता। पुनश्च देव्याः व्यापकताविषये देव्या यात्मविधं जगदात्मशक्त्या निःशेषदेव गुणशक्तिसमूहमृत्या इत्यनेन व्याधेन देव्याः या व्यापकता, देव्या यया एतत् सर्वमपि जगत् आततम् आसमन्तात् विस्तृतं वर्तते इत्यस्मिन् विषये देव्याः व्यापकतां दर्शयति। पुनश्च देव्याः विविधानि स्वरूपाणि यानि सन्ति तेषाम् उल्लेखः 5-12 श्लोके वर्तते। या श्रीः स्वयं सुकृतिनां भुवनेषु लक्ष्मीः पापात्मनां उपधियां बुद्धिः श्रद्धा सदां कुलजनप्रभोस्य लज्जा तां त्वां नता स्म परिपालयति विश्वम्। अत्र या सुकृतिनां भवने स्वयं श्रीः स्वरूपा वर्तते, किन्तु पापात्मनां भवने अलक्ष्मीः स्वरूपा वर्तते। तदीयाम् अर्थात् विदुषां हृदये बुद्धिस्वरूपा वर्तते। सदां कुलजनप्रभवस्य सतां मनसि या श्रद्धास्वरूपे आराधते, पुनश्च कुलजनप्रभवस्य लज्जास्वरूपेण या आराधते, सा श्रीः सा भगवती अस्माभिः स्तूयते। अस्य रूपं कीदृशं वर्तते? अचिन्त्यं रूपं। किं वर्णयामः रूपम् अचिन्त्यमेतत्। एतत् ते रूपं कीदृशं चेत् वर्णनात् परम् अवर्णनीयं रूपम्। आहवेषु चरितानि कीदृशानि? युद्धे चेत् अत्यन्तम् अद्भुतानि चरितानि चेत् ईदृशी देवी यस्याः स्वरूपस्य वर्णनं
पुनश्च देव्याः वैश्विकप्रभावः कीदृशः वर्तते चेत् दुर्गे स्मृता हरसिद्धि किमशेषजन्तोः स्मरणमात्रेण यदा दुर्गादेव्याः स्मरणं कुर्मः चेत् तत्रैव तदानीमेव जन्तोः मानवस्य अशेष या पीडा वर्तते तस्य शमनं इयं देवी करोति चेत् पुनः देव्याः चरित्रस्य वैलक्षण्यं किं चेत् येनोपमा भवति तस्य पराक्रमस्य भगवत्याः पराक्रमस्य उपमा न कापि वर्तते कारणं किं चेत् तत्र वस्तुद्वयं दृश्यते किं चेत् यदा देवी युद्धं करोति चेत् तस्याः कठोरं स्वरूपं द्रष्टुं शक्यते अस्माभिः पुनश्च दैत्यानां हननानन्तरं तेषां दैत्यानां कृते मोक्षमार्गं दर्शयति अतः कृपा अपि वर्तते चेत् चित्ते कृपा समरदृष्टुं तात् दृष्टा त्वयि एव देवी वर्ते भुवनत्रयेऽपि एतादृशं वैलक्षण्यं हे देवी अन्यत्र कुत्रचिदपि द्रष्टुं न शक्यते पुनश्च यदा देवाः स्तुतेः अन्तिमे भागे देव्याः सकाशात् रक्षणं याचन्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन न पाहि चापद्या निस्वनेन च अर्थात् यदा यदा अस्माकं बाधा भवति तदा भवती अस्माकं रक्षणं करोति अनेन भगवती यदा प्रसन्ना अभवत् तदा देवेभ्यः पृच्छत् यत् वेदान्तदृशा सर्वे इदस्मत्तोपि वाञ्छितम् अस्मत्तः यत् किमपि अभिवाञ्छितं भवति चेत् तत् सर्वमपि याचनां कुर्वन्तु तदानीं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते भगवत्या सर्वमपि कृतं नाम सर्वं नाम किं चेत् महिषासुरस्य वधमाध्यमेन यत् आवश्यकमासीत् तत् सर्वमपि देव्या कृतमेव चेत् अन्यत् किमपि अपेक्षितमेव नास्ति किन्तु तथापि यदि चापि वरो देयः त्वयास्माकं महेश्वरी संस्कृता तन्नो हिंसेथाः परमात्मनः यदि हे देवी भवती वरं दातुं मायच्छति चेत् यदा यदा वयं भगवत्याः स्मरणं कुर्मः तदा तदा आगत्य अस्मान् रक्षतु इति इत्थं भगवत्याः राजराजेश्वर्याः महालक्ष्म्याः मध्यमचरित्रमाध्यमेन देव्याः या यत् स्वरूपं वर्तते तस्य सम्पूर्णं चित्रम् अस्माकं पुरस्तात् उपस्थितं भवति पुनश्च इयं देवी महालक्ष्मी स्वरूपा वर्तते यतोहि यः लक्ष्मीं वाञ्छति सः मध्यमचरित्रस्य आदौ पाठं कुरुते एवञ्च प्रथम एवं उत्तरचरित्रस्य अनन्तरं पाठं कुर्यात् चेत् अनेन उत्कीर्णमपि भवति पुनश्च देव्याः आराधनमपि भवति चेत् इत्थं रूपेण अस्माभिः अत्र भगवत्याः महालक्ष्म्याः मध्यमचरित्रस्य श्रवणं कृतं पुनश्च मन्मित्रस्य अत्रिकुमार राजगौर महोदयस्य आभारं व्याहरामि यतोहि अवसरोऽयं तेन दत्तः पुनश्च संस्कृतभारत्याः सौराष्ट्रप्रान्तस्य ये आयोजकाः सन्ति ते सर्वेपि धन्यवादाः तेषामपि आभारम् अभिव्यनस्मि एवञ्च यथाधीतं यथामति भगवत्याः सुरसरस्वत्याः आराधनं मया कृतं तत् सर्वमपि देव्याः चरणयोः समर्प्य विरमामि नमामि च सर्वेभ्यः नमो नमः जय संस्कृतं जय